Sri Subramanya Bhujangam, Level 2, Stanza 17 to 20. Sphurat ratnakeyurahārabhiramah Sphurat ratnakeyurahārabhiramah Chalat kundalashrilasadgandabhagah Chalat kundalashrilasadgandabhagah कटौ पीतवासाः करे चारुशक्तिः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः पुरस्तान्ममास्तां पुरारेस्तनूजः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात् इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात् समुत्पत्यतातं श्रयन्तं कुमारं समुत्पत्यतातं श्रयन्तं कुमारम् हराश्लिष्टगात्रं भजे बालमूर्तिं हराश्लिष्टगात्रं भजे बालमूर्तिम् इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारेशसूनो गुहस्कन्दसेना कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपाणि मयूराधिरूढ पते शक्तिपाणि मयूराधिरूढ कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपाणि मयूराधिरूढ कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपाणि मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वं प्रभोतारकारे सदा रक्ष मां त्वम् कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपाणि मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वम् कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपाणि मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसंज्ञे विचेष्टे प्रशान्तेन्द्रियेणष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं प्रयाणोन्मुखे मय्यनाथे तदानीं धृतं मे दयाळो भवाग्रे गुहत्वं धृतं मे दयाळो भवाग्रे गुहत्वम् प्रशान्तेन्द्रियेणष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं
धृतं मे दयाळो भवाग्रे गुहत्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं धृतं मे दयाळो भवाग्रे गुहत्वम्।